तन्मत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् मालाक्लृप्ता सरस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरधभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिनगता शङ्खपाणिर्मुकुन्दः भूपादौ यस्य नाभिर्वियतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाशिरोध्योर्मुखपविदघनो यस्य वास्तेयमब्धिः अन्दस्तं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रम्यम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशम्।